ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटिदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरहस्यबीजाय चूडामणिकृतविधुर्वलयीकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इत एव खलु पठनीयं व्यतिरेकव्याप्तिः इति, अथवा इदमपि अभवत् वा? इतः एव पठनीयमिति मन्ये। तत्र व्यतिरेकिणि व्यतिरेकव्याप्तिज्ञानं कारणं, तदर्थं व्यतिरेकव्याप्तिं निर्वक्ति। एतावत्पर्यन्तं केवलान्वयी नाम किम् इति जातं। केवलव्यतिरेकी इत्यत्र केवलव्यतिरेकी इति स्थलं किमित्यपि उक्तम्। इदानीं व्यतिरेकव्याप्तेः लक्षणमुच्यते। साध्याभावव्यापकत्वं हेत्वभावश्च यद्भवेत् इति। नाम साध्याभावव्यापकीभूताभावप्रतियोगित्वम् इत्यर्थः। साध्याभावस्य व्यापकत्वं हेत्वभावस्य इति व्यतिरेकयोः व्याप्तिः, अभावयोर्व्याप्तिरित्यर्थः। अत्रेदं बोध्यम्। इदानीम् अत्र अभावः इति द्वेधा आगतं खलु, अतः केन सम्बन्धेन अभावः ग्राह्यः इति चेदुच्यते। यत्सम्बन्धेन यदवच्छिन्नं प्रति येन सम्बन्धेन येन रूपेण व्यापकता गृह्यते तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्नाभाववत्ता ज्ञानात् तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्न अभावस्य सिद्धिरिति अर्थ। सिद्धिरिति नाम यत्सम्बन्ध नाम वह्नि धूमस्थले स्वीकुर्मश्चेत् संयोगसम्बन्धेन वह्नित्वावच्छिन्नं प्रति संयोगसम्बन्धेन धूमत्वेन रूपेण अत्र विपरीतं। नाम संयोगसम्बन्धेन धूमत्वावच्छिन्नं प्रति संयोगसम्बन्धेन वह्नित्वेन रूपेण वह्नेः व्यापकत्वं गृह्यते इति कृत्वा तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावत्ता ज्ञानात् नाम धूमत्वावच्छिन्न संबंध नाम संयोगसम्बन्धावच्छिन्न प्रतियोगिताक धूमत्वावच्छिन्नाभाववत्ता ज्ञानात् तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्नाभावस्य सिद्धिः। नाम संयोगसम्बन्धावच्छिन्न वह्नित्वावच्छिन्न प्रतियोगिताक अभावस्य सिद्धिरिति। इत्थञ्च यत्र विशेषणतादिसम्बन्धेनेतरत्वव्यापकत्वं गन्धाभावे गृह्यते तत्र गन्धाभावेन इतरत्वात्यन्ताभावः सिद्ध्यति। नाम इदानीम् अत्र पृथिवी इतरेभ्यो भिद्यते गन्धात् इत्यत्र केन सम्बन्धेन नाम तत्र साध्यतावच्छेदकसम्बन्धः कः? विशेषणता नाम स्वरूपसम्बन्धः इत्यभिप्रायः। तर्हि स्वरूपसम्बन्धः तत्र साध्यतावच्छेदकसम्बन्धः। तर्हि इतरभेद अभावः, इतर नाम विशेषणतादिसम्बन्धेन इतरत्वव्यापकत्वम्। इतरत्वं नाम किं? साध्याभावः। इतरभेदः साध्यं चेत् इतरभेदाभावः इतरत्वं साध्याभावः। अतः इतरत्वं नाम किं? भेदः। पृथिवी इतरत्वं नाम पृथिवी भेदः इतरत्वं। तस्य केन सम्बन्धेन व्यापकत्वं गन्धाभावे गृह्यते? नाम यत्र यत्र स्वरूपसम्बन्धेन पृथिवी भेदः तत्र स्वरूपसम्बन्धेन गन्धाभावः, अथवा समवायसम्बन्धावच्छिन्न प्रतियोगिताक गन्धत्व समवायसम्बन्धावच्छिन्न गन्धत्वावच्छिन्न प्रतियोगिताकाभावे स्वरूपसम्बन्धेन अभाव नाम स्वरूपसम्बन्धेन तादृशे अभावे व्यापकत्वं गृह्यते इति उच्यते। तत्र गन्धाभावाभावेन इतरत्वात्यन्ताभावः सिद्ध्यति। गन्धाभावाभावेन नाम तदभावाभावेन नाम गन्धाभावस्य अभावेन गन्धेन इतरत्वस्य अत्यन्ताभावः इतरभेदाभावः तत्र नाम पृथिवीतरभेदः इतरत्वस्य अत्यन्ताभावः इति अथवा इतरभेदः इति उभयमपि अग्रे उच्यते। नाम इतरत्वस्य भेदस्य अत्यन्ताभावः पृथिव्यां सिद्ध्यति। तर्हि पूर्वोक्त सामान्यमुखव्याप्तेः अर्थवर्णनं तावत् किञ्चित् भिन्नतया वक्तव्यं भवति।
नाम इदानीं किमुक्तम् अभावज्ञानात् नाम नाम इदानीं वन्यभाव धूमाभावयोः केन सम्बन्धेन व्याप्य व्यापकभावः स्वरूपसम्बन्धेन यत्र यत्र स्वरूपसम्बन्धेन वन्यभावः तत्र स्वरूपसम्बन्धेन धूमाभावः तर्हि धूमाभावस्य स्वरूपसम्बन्धावच्छिन्नप्रतियोगिता का अभावात् धूमात् अभावः नाम धूमाभावस्य अभावः किं स्वरूपः भवति धूमरूपः भवति तर्हि तेन तदभावः सिद्ध्यति नाम वन्यभावस्य अभावः सिद्ध्यति यत्सम्बन्धेन यद्धर्मावच्छिन्नं प्रति येन सम्बन्धेन येन रूपेण व्यापकता व्यापकत्वं कुत्र अस्ति हेत्वभावे व्यापकत्वम् अस्ति तर्हि यत्सम्बन्धेन यदवच्छिन्नं प्रति नाम स्वरूपसम्बन्धेन वन्यभावत्वावच्छिन्नं प्रति येन सम्बन्धेन स्वरूपसम्बन्धेन येन रूपेण धूमाभावत्वेन रूपेण धूमाभावस्य व्यापकता तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्न अभाववत्ता ज्ञानात् नाम स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मः इति शब्देन प्रकृते धूमाभावत्वं ग्राह्यं धूमाभावत्वावच्छिन्न अभावः नाम धूमः धूमाभावाभाववत्ता ज्ञानात् नाम धूमज्ञानात् तत्सम्बन्धावच्छिन्न प्रतियोगिताक तदभावावच्छिन्नस्य तद्धर्मावच्छिन्न अभावः नाम वन्यभावत्वावच्छिन्न प्रतियोगिताक अभावः वह्निः वन्यभावाभावस्य सिद्धिः इति वह्निमान् धूमात् इत्यत्र प्रकृते स्वीकुर्मश्चेत् गन्धाभावः भवति हेत्वभावः साध्याभावः किं भवति पृथिवीतर भेदाभावः पृथिवीतरत्वं भेदाभावः भेद प्रतियोगितावच्छेदक स्वरूपः तर्हि पृथिवीतरत्वं तर्हि यत्सम्बन्धेन यदवच्छिन्नं प्रति नाम इतर भेद अभावत्वावच्छिन्नं प्रति येन सम्बन्धेन येन रूपेण व्यापकत्वं स्वरूपसम्बन्धेन धूमा गन्धाभावत्वेन रूपेण गन्धाभावस्य व्यापकत्वम् इत्यतः तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्नाभाववत्ता ज्ञानात् स्वरूपसम्बन्धावच्छिन्न प्रतियोगिताक गन्धाभावत्वावच्छिन्नाभाववत्ता ज्ञानात् किं सिद्ध्यति तत्सम्बन्धावच्छिन्न प्रतियोगिताक तद्धर्मावच्छिन्नाभावः स्वरूपसम्बन्धावच्छिन्न इतरत्वावच्छिन्न प्रतियोगिताका भावः इतरत्वाभावः तत्र पृथिव्यां सिद्ध्यति तदेव अधः उच्यते इत्थञ्च यत्र विशेषणतादि सम्बन्धेन इतरत्व व्यापकत्वं गन्धाभावे गृह्यते नाम स्वरूप सम्बन्धेन गन्धाभावत्व इतरत्वं नाम किं पृथिवीतर भेदाभावत्वं पृथिवीतरत्वस्य व्यापकत्वं गन्धाभावे केन सम्बन्धेन स्वरूप सम्बन्धेन गन्धाभावत्वेन रूपेण गन्धाभावे व्यापकत्वं गृह्यते तत्र गन्धाभावे गन्धाभावाभाववान् गन्धाभावाभावेतरत्वात्यन्ताभावः सिद्ध्यति गन्धाभावाभावेन नाम गन्धेन गन्धाभावाभावः नाम गन्धः तेन इतरत्वात्यन्ताभावः सिद्ध्यति तदेव खलु पृथिवी इतरत्वात्यन्ताभाववती इत्येव खलु तत्र पृथिवी इतरेभ्यो भिद्यते इति तत्र तथा यदि नाम इदानीं स्वरूपसम्बन्धः कदा गच्छति यदि अत्यन्ताभावः साध्यं चेत् पृथिवी इतरेभ्यो भिद्यते गन्धात् इत्यत्र यदि पृथिवीतरत्वस्य अत्यन्ताभावः स्वरूपसम्बन्धेन साध्यते इति उच्यते चेत् पूर्वोक्तम् यदि इतरभेदः एव साध्यम् इति उच्यते चेत् तादात्म्यसम्बन्धेन यत्र तु तादात्म्यसम्बन्धेन इतरत्वव्यापकत्वं गन्धाभावस्य गृह्यते तत्र तादात्म्यसम्बन्धेन इतरस्य अभावः पृथिवीतरभेदः इत्यभिप्रायः तदेव नाम अत्यन्ताभावः साध्यं वा अन्योन्याभावः साध्यं वा इति स एव अन्योन्याभावः तदेव खलु उच्यते तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताका भावः अन्योन्याभावः तादात्म्येतर सम्बन्धावच्छिन्न प्रतियोगिताका भावः अत्यन्ताभावः इति एवं यत्र संयोगसम्बन्धेन धूमं प्रति संयोगसम्बन्धेन वह्नेर्व्यापकता गृह्यते तत्र संयोगसम्बन्धावच्छिन्न प्रतियोगिताक वह्न्यभावेन जलः कृते संयोगसम्बन्धावच्छिन्न प्रतियोगिताक धूमाभावः सिद्ध्यति इति
अत्र उच्यते। तदेव इदं समानमेव। अत्र च व्यतिरेकव्याप्तिग्रहे व्यतिरेकसहचारज्ञानं कारणं। यथा अन्वयव्याप्तिग्रहे अन्वयसहचारज्ञानं, व्यतिरेकव्याप्तिस्थले व्यतिरेकसहचारग्रहः नाम अभावयोः सहचारग्रहः समानाधिकरण्यज्ञानं। केचित्तु व्यतिरेकसहचारेण अन्वयव्याप्तिरेव गृह्यते, न तु व्यतिरेकव्याप्तिज्ञानं व्याप्तिज्ञानम् इति कारणम् इति। नाम अन्वयव्यतिरेकसहचारज्ञानात् अन्वयव्याप्तिरेव भवति इति केचन वदन्ति। केचन तु अन्वयसहचारज्ञानेन अन्वयव्याप्तिः, व्यतिरेकसहचारज्ञानेन व्यतिरेकव्याप्तिः तुल्यवित्तिवेद्यतया। नाम तुल्यं तत्र वक्तव्यम् इति यथासङ्ख्यम्। यत्र व्यतिरेकसहचारात् व्याप्तिग्रहः तत्र व्यतिरेकी इत्युच्यते, तदेव उच्यते। इदानीं केवलव्यतिरेकी, अन्वयव्यतिरेकी। यत्र व्यतिरेकसहचारज्ञानात् व्याप्तिः उच्यते तत्र व्यतिरेकी इति हेतुः। साध्यप्रसिद्धिस्तु घटादावेव जाता पश्चात् पृथिवीत्वावच्छेदेन साध्यते इति वदन्ति। इदं केचन मतं। पृथिवीतरेभ्यो भिद्यते गन्धवत्वादित्यत्र तत्र आदौ तावत् एकत्र साध्यप्रसिद्धिर्भवतु घटादौ। वस्तुगत्या इदं भागासिद्धिः इति तत्र नीलकण्ठ्याम् उक्तं। पक्षतावच्छेदकाश्रये क्वचित् पक्षे घटादौ साध्यसिद्धेः तत्र भागासिद्धिर्भवति इत्युक्तम्। अत एव इदं वदन्ति इत्यनेन इदं तथा तत्र स्वारस्यं नास्ति इति सूचितम्। अनन्तरम् अर्थापत्तिस्तु नैवेह प्रमाणान्तरमिष्यते व्यतिरेकव्याप्तिबुद्ध्या चरितार्था हि सा यतः। इदानीम् अर्थापत्तिः प्रमाणान्तरमिति केचन मन्यन्ते। मीमांसकानां मते एवं वेदान्तिनां च मते अर्थापत्तिः अतिरिक्तं पृथगेव प्रमाणम् इति। इदमपि पूर्वम् आगतमेव, अतः अत्र बहु विश्लेषणं तथा नापेक्षते। तथापि किञ्चित् यथाशक्ति पठामः। तथा हि यत्र देवदत्तस्य शतवर्षजीवित्वं ज्योतिषशास्त्रादवगतं, जीविनः गृहासत्वं च प्रत्यक्षादवगतं, तत्र शतवर्षजीविनः गृहासत्वं बहिस्सत्वं विना अनुपपन्नमिति बहिस्सत्वं कल्प्यते इति मीमांसकानां मतं। नाम एकस्य तत्र कुण्डलिनी दृष्टा, नाम कुण्डली इत्युच्यते खलु, नाम लग्नचक्रं वा किमपि जन्मचक्रं वा दृष्टं। तत्र ज्ञायते यत् अयं शतायुः इति ज्ञायते। किन्तु सः कदापि गृहे नैव दृश्यते, गृहे नास्ति, गृहात् कश्चित् अन्यत्रैव गतः। तर्हि अयं गृहे नास्ति, किन्तु ज्योतिषशास्त्रेण तावत् तस्य शतवर्षित्वं शतवर्षजीवित्वं तावत् अवगम्यते। तर्हि इदानीं बहिस्सत्वम् अत्र कल्प्यते। बहिस्सत्वं नाम गृहात् बहिः अन्यत्र क्वचित् अस्ति इति तत्र कल्प्यते। कथं? ज्योतिषशास्त्रात् शतवर्षजीवित्वम् अवगतं, जीविनः गृहासत्वं नाम जीविनः इत्यनेन अस्य जीवित्वं सिद्धं ज्योतिषशास्त्रात्। अतः जीविनः गृहासत्वं किं साधयति इत्युक्तौ बहिस्सत्वं साधयति। जीविनः गृहासत्वं च प्रत्यक्षादवगतं, तत्र शतवर्षजनजीविनः गृहासत्वं यद्विना यदनुपपन्नं तत्तेन आक्षिप्यते। नाम जीवित्वे सति गृहासत्वं विना बहिस्सत्वम् अनुपपन्नम् इत्यतः बहिस्सत्वं कल्प्यते। यदा यत्र तु अर्थापत्तिप्रमाणेन सिद्ध्यति विषयः तत्र कल्प्यते इति प्रयोगः क्रियते। तथा च बहिस्सत्वं तत्र कल्प्यते इति, यद्विना यदनुपपन्नं। जीविनः शतवर्षजीविनः गृहासत्वं विना बहिस्सत्वम् अनुपपन्नम् इत्यतः बहिस्सत्वं तत् तेन आक्षिप्यते। बहिस्सत्वं शतवर्षजीवित्वे सति गृहासत्वेन आक्षिप्यते इति तैः तत्र उच्यते। इदं तावत् नैयायिकैः अनुमानेन गतार्थत्वात् न इष्यते। तत् अनुमानेन गतार्थं कथम् इति चेत् उच्यते। तथा हि यत्र जीवित्वस्य बहिस्सत्व गृहासत्व अन्यतर व्याप्यत्वं बहिस्सत्व गृहसत्वान्यतर व्याप्यत्वं गृहीतं। नाम किं? यो यः जीवति सः गृहे वा स्यात् बहिर्वा स्यात्। तर्हि यत्र यत्र जीवित्वं तत्र गृहसत्व बहिस्सत्व अन्यतरत्वम्। एवं खलु? सः गृहे वा स्यात् बहिर्वा स्यात्। तर्हि जीवित्वं बहिस्सत्व गृहसत्व अन्यतर व्याप्यं। बहिस्सत्व गृहसत्व अन्यतरत्व व्याप्यम् इति अत्र व्याप्तिग्रहः। तत्र अन्यतर सिद्धौ नाम किं? बहिस्सत्वं तत्र सिद्धं जायमानायां गृहसत्वबाधात्। अयं जीवति इति तु शास्त्रप्रमाणेन ज्ञायते।
तर्हि गृहसत्त्वं तावत् प्रत्यक्षतया तावत् बाध्यते गृहसत्त्वबाधात् प्रत्यक्षात् बहिस्सत्त्वम् अनुमितौ भासते तर्हि अयं चैत्रः बहिरस्ति गृहासत्त्वे सति शतवर्षजीवित्वात् गृहासत्त्वे सति शतवर्षजीवित्वात् इति तत्र अनुमानप्रयोगः यत्र यत्र जीवितग्रहाण्यतरत्वेन रूपेण भवतु इदमेव सिद्ध्यति अन्यदुच्यते इदं प्रसिद्धम् एवं पीनो देवदत्तः दिवा न भुङ्क्ते इत्यादौ पीनत्वस्य भोजनव्याप्यत्वात् यत्र यत्र पीनत्वं तत्र भोजनं तर्हि यथा पूर्वं यत्र यत्र जीवित्वं तत्र बहिस्सत्त्व गृहसत्त्वान्यतरत् तद्वत् भोजनव्याप्यत्वापगमात् भोजन सिद्धौ च नाम भोजनं तु तेन क्रियते इति ज्ञायते दिवा भोजनं तावत् प्रत्यक्षात् बाध्यते दिवा भोजन बाधे सति रात्रिभोजनं सिद्ध्यति पीनो देवदत्तः दिवा न भुङ्क्ते रात्रौ भुङ्क्ते रात्रिभोजनवान् अथवा पीनो देवदत्तः रात्रिभोजनवान् दिवा भुञ्जानत्वे सति पीनत्वात् देवदत्तः रात्रिभोजनवान् दिवा भुञ्जानत्वे सति पीनत्वात् इति तत्र अनुमानप्रयोगः इदम् अर्थापत्तेः प्रमाणान्तरत्वनिरासः अनेन कृतः इतः परम् इदानीम् अनुपलब्धिः अभावप्रत्यक्षस्य आनुभाविकत्वात् अनुपलम्भोऽपि न प्रमाणान्तरम् अभावस्य प्रत्यक्षस्य अभावप्रत्यक्षं तावत् आनुभाविकं प्रत्यक्षमित्यनेनैव तत्र इन्द्रियेणैव यथा घटः ज्ञायते गृह्यते तद्वत् घटाभावोऽपि तेनैवेन्द्रियेण गृह्यते इति प्रत्यक्षतः इति सिद्धम् व्याप्तिरपि अस्माकं प्रसिद्धं येनेन्द्रियेण या व्यक्तिर्गृह्यते तेनैवेन्द्रियेण तन्निष्ठा जातिस्तदभावश्च गृह्यते इति तर्हि अभावस्यापि प्रत्यक्षप्रमाणेनैव ज्ञानात् पुनः अनुपलब्धिः इति तत्प्रमाणान्तरं किञ्च अनुपलम्भस्य अज्ञातस्य हेतुत्वे ज्ञान अकरणकत्वात् प्रत्यक्षत्वम् इदानीं किम् अनुपलब्धिः इत्युक्तं नाम उपलब्ध्यभावः उपलब्ध्यभावः किं ज्ञातं सत् कारणम् उत अज्ञातं सत् कारणं नाम उपलब्ध्यभावस्य ज्ञानं कारणं वा उपलब्ध्यभावः मात्रं कारणं वा यद्युपलब्ध्यभावः कारणमित्युच्यते तर्हि ज्ञान अकरणकं ज्ञानं तत्र कारणं न उपलब्ध्यभावमात्रं कारणं तर्हि उपलब्ध्यभावमात्रं चेत् तद् ज्ञानं न तर्हि उपलब्ध्यभावेन जायमानं यत् अभावज्ञानं तत् ज्ञान अकरणकत्वात् तत् प्रत्यक्षं स्यात् इति तस्य प्रत्यक्षत्वं वक्तव्यम् अतः तत्तु नैव सिद्ध्यति नैवेश्यते यतः प्रत्यक्षं नाम इन्द्रियार्थसन्निकर्षोत्पन्नमेव ज्ञानं भवति ज्ञातस्य हेतुत्वे नाम उपलब्ध्यभावस्य ज्ञानं तत्र अनुपलब्धि ज्ञाने तत्र कारणं भवति करणं भवति इति उच्यते तत्रापि अनुपलम्भान्तर अपेक्षा नाम उपलब्ध्यभाव ज्ञानं तर्हि तस्यापि पुनः ज्ञानम् इत्येवं रूपेण तत्र अनवस्थारूपदोषः स्यात् इत्यतः तत्र उपलब्ध्यभावः नाम अनुपलब्धिः इति यदुच्यते तदपि तत्र प्रत्यक्ष प्रमाणान्तरम् अथवा स्वतन्त्रं प्रमाणं न भवितुमर्हति इति जातम् अनन्तरं चेष्टा इति केचन चेष्टायाः तत्र प्रमाणान्तरत्वम् अङ्गीकुर्वन्ति तदपि निराक्रियते एवं चेष्टा न प्रमाणान्तरं तस्याः संकेतग्राहक शब्दस्मारकत्वेन लिप्यादि समशीलत्वात् शब्दे एव अन्तर्भावात् यदि संकेतः क्रियते चेष्टा इति यदुच्यते संकेतः तद् तेन वस्तुगत्या शब्दः अनुमीयते यतः चेष्टा विशेषस्य शब्द विशेषे तत्र व्याप्तिर्गृह्यते इत्यतः चेष्टया शब्दस्य स्मरणं भवति शब्दस्मरणे सति तत्र शाब्दबोधो भवति इति तत्र शब्दप्रमाणादेव तत्र शाब्दबोधो भवति न तु तत्र चेष्टया इत्यतः चेष्टा न प्रमाणान्तरम् यत्र च व्याप्त्यादिग्रहः तत्र अनुमितिरेव यत्र तु व्याप्तिर्गृह्यते इत्युक्तं तर्हि व्याप्तिज्ञानात् चेत् व्याप्तिरेव यत्र एवं इति बहुधा उक्तं तत्र आगन्तव्यम् इति ज्ञानम् इत्यतः यदि एवं चेष्टा क्रियते चेत् आगन्तव्यम् इति तेन यदि व्याप्तिर्गृह्यते तर्हि तत्र अनुमानादेव तत्र भवति इति अथवा यदि एवं यदा दृश्यते तदा सर्वदा तेन
ओ एवम् उच्यते चेत् आगच्छ इति तेन अभिप्रेतम् इति आगच्छ इति शब्दं यदि सः स्मरति चेत् तर्हि शाब्दबोधः तर्हि फलं तावत् किम् एवम् उच्यते चेत् सः आगच्छेत् तर्हि फलं तु तत् फलं तु किं भवति कर्म आगमनरूपं कर्म तत्र फलं तर्हि तत् फलम् अनुमित्या वा भवति वा नाम अनुमितिरूपज्ञानात् तत्र ज्ञान जानाति इच्छति यतते ततः प्रवर्त ततः कर्म इत्येवं रूपेण तत् कर्म भवति वा उत शाब्दज्ञानात् भवति वा इत्यत्र तु यत्किञ्चित् भवतु उभयमपि नाम उभय अन्यतरद् भवितुं तत्र अर्हति इति तत्र अभिप्रायः एवं चेष्टापि न प्रमाणान्तरं तस्याः संकेतग्राहकशब्दस्मारकत्वेन लिप्यादिसमशीलत्वात् शब्दे एव अन्तर्भावात् यत्र च व्याप्त्यादिग्रहः तत्र अनुमितिरेव जातः इदानीं प्रमाणान्तरत्वादि निरासः कृतः तर्हि चत्वारि एव प्रमाणानि इति स्थापितम् इतः परं ज्ञानस्य निरूपणम् अभवत् अतः सुखं तदुत्तरं सुखं निरूपयति सुखं तु जगतामेव काम्यं धर्मेण जायते सुखं तु जगतामेव काम्यं धर्मेण जायते धर्मः नाम किं विहितकर्मजन्यो धर्मः धर्मेण जायते सुखं जगतामेव नाम सर्वेषामेव काम्यं नाम सर्वेषाम् अनुकूलतया वेदनीयं सुखमिति यदुक्तं तत् अभिप्रायः तर्हि काम्य अभिलाषविषयः नाम इच्छाविषयः धर्मेण जायते नाम धर्मत्वेन सुखत्वेन कार्यकारणभावः धर्मत्वेन धर्मस्य पुण्यस्य सुखत्वेन सुखं प्रति कारणत्वम् इत्यभिप्रायः दुःखं निरूपयति अधर्मजन्यं दुःखं स्यात् प्रतिकूलं सचेतसाम् अधर्मत्वेन तर्हि दुःखं प्रति अधर्मः कारणं पापम् अधर्मत्वेन दुःखत्वेन कार्यकारणभावः इत्यर्थः सर्वेषां प्रतिकूलतया वेदनीयं दुःखम् इत्यभिच्यते प्रतिकूलमिति स्यात् सचेतसां सचेतसां नाम सर्वेषामेव जीवानां प्रतिकूलतया वेदनीयं भवति दुःखत्वज्ञानादेव सर्वेषां स्वाभाविकद्वेषविषयः इत्यर्थः तर्हि यत्र दुःखं तत्र यद्यद् दुःखम् अथवा यद्यद् दुःखत्वेन अवगतं तत्र सर्वत्रापि द्वेषज्ञानं नाम दृष्टं भवति तत् इष्टं न भवति यत्र तु सुखत्वेन ज्ञानं तत्र इष्टम् इति व्यवहारः अनन्तरं सुखदुःख इच्छां निरूपयति निर्दुःखत्वे सुखे चेच्छा तज्ज्ञानादेव जायते इच्छा च तदुपाये स्यादिष्टोपायत्वधीर्यदि इच्छा द्विविधा भवति फलविषयिणी उपायविषयिणी नाम फलेच्छा उपायेच्छा इति उच्यते फलं तु सुखं दुःखाभावश्च सुखं वा भवति दुःखाभावोऽपि वा भवति तत्र फलेच्छां प्रति फलज्ञानं कारणम् अत एव पुरुषार्थः सम्भवति नाम पुरुषार्थः नाम किं यज्ञातं सत् स्ववृत्ततया इष्यते स पुरुषार्थः इति तल्लक्षणात् सुखमेव पुरुषार्थः अतः केचन धर्मः इति पुरुषार्थः नाम किम् इति चेत् धर्मः नाम सुखम् इति वदन्ति फलेच्छा सुखविषयिणी इच्छा फलेच्छा भवति तत् यद्यत् सुखसाधनं तत्र सर्वत्रापि इच्छा भवति सा उपायेच्छा भवति इतरेच्छानधीनेच्छा विषयत्वं सुखत्वम् इति फलितोऽर्थः फलत्वं नाम किं नाम सुखत्वं नाम किम् इतरेच्छा अनधीनेच्छा विषयत्वम् उपायेच्छां प्रति इष्टसाधनता ज्ञानं कारणम् उपायेच्छां प्रति किम् इष्टसाधनं भोजने किमर्थम् इच्छा तृप्तौ इच्छा तद् इष्टं तृप्तिरिष्टा इष्टसाधनं भवति भोजनम् अतः भोजने अतः भोजने अस्माकम् इच्छा तर्हि भोजनेच्छां प्रति किं कारणम् इष्टसाधनता ज्ञानं कारणम् इदं भोजनं मदिष्टसाधनं तृप्त्यात्मकम् इष्टं साधयति इत्यतः इदं भोजनं मदिष्टसाधनम् इत्यष्टसाधनता ज्ञानं ततः भोजने इच्छा भोजनं मे भवतु अथवा भोजनं करवाणि इति इच्छा अनन्तरं चिकीर्षा कृतिसाध्यत्वप्रकारेच्छा च या भवेत् तद्धेतकृतिसाध्येष्टसाधनत्वमतिर्भवेत् चिकीर्षा कर्तुमिच्छा इदानीं कृतिसाध्यत्वप्रकारिका कृतिसाध्य क्रियाविषयिणी इच्छा चिकीर्षा कृतिसाध्यत्वप्रकारिका कृतिसाध्यक्रियाविषयिणी च इच्छा नाम किम् इदानीं भोजनं कर्तव्यं तर्हि भोजनं कृतिसाध्यं वा न वा भोजनं कर्तुं शक्यते वा न वा कृतिसाध्यम् अतः भोजने भोजनं किं क्रिया कृतिसाध्या क्रिया भोजनं
अनन्तरं तत्र किमस्ति कृतिसाध्यत्वं प्रकारतया भाति भोजनं कृतिसाध्यम् इति इच्छा तर्हि कृतिसाध्यत्व प्रकारिका कृतिसाध्य क्रिया विषयिणी कृतिसाध्य क्रिया का भोजन क्रिया विषयिणी इच्छा चिकीर्षा पाकं कृत्या साधयामि इति तदनुभवात् अत्र पाकम् इति स्वीकृतः पाकः कृतिसाध्य क्रिया पाके कृतिसाध्यत्वं तर्हि कृतिसाध्यत्व प्रकारिक कृतिसाध्य पाकात्मक क्रिया विषयिणी क्रिया इच्छा कथं भवति पाकं कृत्या साधयामि इति तस्य अभिलापः अभिव्यक्तिः चिकीर्षां प्रति किं कारणं चिकीर्षा कृतिसाध्यत्व प्रकारेच्छा च या भवेत् इति तस्य लक्षणम् उक्तं नाम चिकीर्षा नाम का कृतिसाध्यत्व प्रकारिका इच्छा चिकीर्षा जाता तर्हि तस्य कारणं किं कृतिसाध्येष्टसाधनमतिर्भवेत् कृतिसाध्यत्व इष्टसाधनत्व मतिः ज्ञानं भवेत् चिकीर्षां प्रति कृतिसाध्यता ज्ञानम् इष्टसाधनता ज्ञानं च कारणं तद्धेतुरिति अत एव वृष्ट्यादौ कृतिसाध्यता ज्ञानाभावात् न चिकीर्षा किमर्थं वृष्टिं साधयामि इति इच्छा न भवति अहमिदानीं वृष्टिं परिकल्पयामि इति इच्छा न भवति कुतः तत् कृतिसाध्यं न यद्यपि तद् इष्टसाधनं घर्मकाले अथवा यदा कदापि वा भवतु सकाले वृष्टिरपेक्षते तर्हि इष्टसाधनं तत् वृष्ट्या सुखं जायते यतः सस्यं भवति जलमागच्छति सर्वं द्रष्टुं सम्यक् भवति इत्यादिकं तर्हि तद् इष्टसाधनं नाम तथापि तत् कृतिसाध्यं वा नास्ति चन्द्रः इष्टसाधनं भवति किन्तु चन्द्रस्य आनयनं यदस्ति तत् इष्टसाधनं भवति चेदपि कृतिसाध्यं न भवति इत्यतः तत्र इच्छा तत्र चिकीर्षा न जायते इच्छा तु जायते किन्तु तत्र चिकीर्षा न जायते कृतिसाध्यत्वाभावात् अत एव वृष्ट्यादौ कृतिसाध्य ज्ञानाभावात् न चिकीर्षा किन्तु पुनः वृष्टेः यत् साधनं तत्र इच्छा यथा कारीरीष्टिः इति काचित् इष्टिरस्ति नाम यागविशेषः तादृशयागः क्रियते चेत् झटिति वृष्टिर्भवति इति वेदे उच्यते तर्हि कारीरीष्टौ पुनः इच्छा किमर्थं तत् वृष्टिं साधयति तत् कृतिसाध्यं च भवति तत् इष्टसाधनं किमर्थम् इष्टसाधनस्य साधनं प्रति अतः इष्टसाधनं किं वृष्टिः इष्टं किं सुखं वा किमपि अस्ति तस्य साधनं भवति वृष्टिः वृष्टेः साधनं कारीरीष्टिः अत्र इष्टसाधनसाधने कृतिसाध्यत्वम् अस्ति इत्यतः तत्र चिकीर्षा भवति कारीरीष्टौ न तु वृष्टौ कृतिसाध्यत्वाभावात् बलवद्विष्टहेतुत्व मत स्यात् प्रतिबंधिका तत्रापि पुनः बलवद्विष्टसाधनता ज्ञानं प्रतिबंधकम् नाम बलवत् द्विष्टं नाम किं द्वेषविषयीभूतं द्विष्टम् इति उच्यते बलवद्विष्टं यथा इदानीम् अन्नमस्ति किञ्चित् तत्र मधु अप्यस्ति विषमप्यस्ति मधु विषसंपृक्तम् अन्नं तादृश अन्नस्य भोजनम् इदानीं पश्यतु तत्र मधुसंपृक्तम् इदं कृतिसाध्यं वा न वा अन्नस्य भोजनं कृतिसाध्यं तद् मधुसंपृक्तं वा भवतु विषसंपृक्तं वा भवतु भोजनं तु कृतिसाध्यम् इट् इस् पासिबल् किन्तु एवमेव तद् इष्टसाधनं वा इत्युक्तौ मधुसंपृक्तत्वात् इष्टसाधनं मधुसंपृक्तमन्नम् इत्यतः मधुसंपृक्तान्नभोजनम् इत्यतः तद् इष्टसाधनं भवति किन्तु तत्रैव विषमपि अस्ति तर्हि किं तत्र चिकीर्षा जायते वा इति चेत् तथा न किमर्थं तत्र बलवद्विष्टसाधनत्वज्ञानमप्यस्ति यथा इष्टसाधनत्वज्ञानं मधुसंपृक्त अन्नभोजने अस्ति तद्वद् विषसंपृक्तत्वात् बलवद् द्विष्टसाधनत्वज्ञानमप्यस्ति किमर्थं विषसंपृक्तान्नभोजने मरणं भवति मरणं च द्विष्टं बलवद्दुष्टम् अत्यन्तं दुष्टं तत् अतः तत्र किं क्रियते बलवद्दुष्टसेतुत्वं तत्र अस्ति इत्यतः यद्यपि कृतिसाध्यत्व इष्टसाधनत्व प्रकारक ज्ञानमस्ति तथापि तत्र चिकीर्षा न जायते नाम चिकीर्षा भवति चेत् कृतिः तदुत्तरं कर्म खलु तर्हि तादृश भोजने प्रवर्तेत कुतः तादृश प्रवर्तने भोजने न प्रवर्तते इति चेत्
चिकीर्षां प्रति प्रवृत्तिं प्रति चिकीर्षा कारणं चिकीर्षां प्रति प्रतिबन्धकीभूतं बलवद्विष्टसाधनता ज्ञानं तत्रास्ति इत्यतः तत्र प्रतिबन्धकवशात् चिकीर्षा न जायते यतश्चिकीर्षा न जायते ततः कृतिर्न जायते ततः तादृशभोजने नैव प्रवर्तते बलवद्द्वेषः प्रतिबन्धकः इत्यन्ये द्वेषः एव प्रतिबन्धकः द्विष्टसाधनता ज्ञानपर्यन्तं नापेक्षते यतः द्वेषः इति यथा इच्छा अस्ति तद्वत् द्वेषः अपि पृथक् गुणः अस्ति खलु अतः इच्छा प्रयोजिका द्वेषः प्रतिबन्धिका इति केचन वदन्ति किन्तु तदपेक्षया द्विष्टसाधनता ज्ञानम् इत्येव समीचीनम् इति उच्यते तद्धेतुत्वबुद्धेस्तु हेतुत्वं कस्यचिन्मते बलवद् अनिष्टसाधनता ज्ञान अत्वज्ञानं कारणमित्यर्थः इदानीं केचन किं वदन्ति इति चेत् यथा कृतिसाध्यत्वज्ञानम् इष्टसाधनत्वज्ञानं चिकीर्षां प्रति कारणं तद्वत् बलवत् अनिष्टज्ञानम् अपि कारणम् पूर्वं किमुक्तं प्रतिबन्धकमित्युक्तं बलवद्विष्टसाधनता ज्ञानं प्रतिबन्धकमित्युक्तम् अत्र तु बलवद् अनिष्टज्ञानं कारणं बलवद् अनिष्ट तदहेतुत्वबुद्धेस्तु बलवत् अनिष्ट अजनकत्वज्ञानम् अपि कारणं नाम चिकीर्षां प्रति बलवदनिष्टं न जनयति इति ज्ञानं बलवदनिष्ट अनुबन्धित्वम् इति एतावत्पर्यन्तं नागतम् अत्र किमुच्यते इदानीं कृतिसाध्यत्वज्ञानम् इष्टसाधनत्वज्ञानं बलवदनिष्ट अजनकत्वज्ञानमपि नाम बलवदनिष्टं न जनयति इदं नाम इदानीं मधु विषसम्पृक्तान्न भोजने बलवदनिष्टं किं मरणं तादृश मरण जनकमिदम् इति ज्ञानमस्ति न तु बलवदनिष्ट अजनकत्वं तत्र ज्ञायते मधु विषसम्पृक्तान्न भोजने बलवदनिष्ट अजनकत्वज्ञानं नास्ति बलवदनिष्ट जनकत्वज्ञानमेव अस्ति इति कृत्वा बलवदनिष्ट अजनकत्वज्ञानरूपकारणाभावात् न जायते पूर्वं किमुक्तं बलवद्विष्टसाधनता ज्ञानं प्रतिबन्धकमित्यतः चिकीर्षा न जायते इत्युक्तं नाम प्रतिबन्धकवशात् चिकीर्षा न जायते इति एते तु किं वदन्ति बलवदनिष्ट अजनकत्वज्ञानरूपकारणाभावात् न चिकीर्षा जायते यथा शक्तिस्थले उच्यते खलु किं तत्र मन्यभावः मणिः प्रतिबन्धको वा उत मन्यभावः कारणं वा इतिवत् पूर्वं तावत् द्विष्टसाधनता ज्ञानं प्रतिबन्धकम् इदानीं तु अनिष्ट अजनकत्वज्ञानं कारणमित्युच्यते कारणाभावात् न कार्यमुत्पद्यते पूर्वं तु प्रतिबन्धकवशात् कार्यं नोत्पद्यते इति भेदः पक्षद्वये द्वेषं निरूपयति दुष्टसाधनता बुद्धिर्भवेत् द्वेषस्य कारणं दुःखोपाय विषयकं द्वेषं प्रति बलवद्विष्टसाधनता ज्ञानं कारणं बलवत् द्विष्टसाधनता ज्ञानम् इदं बलवद्विष्टसाधनम् इति ज्ञायते चेत् तस्मिन् द्वेषः सर्पे कुतो द्वेषः तद् द्विष्टसाधनं बलवद्विष्टं किं मरणं मरणस्य साधनं सर्पदंशनम् अतः सर्पे सर्पदंशनं प्रति सर्पः कारणम् इत्यतः सर्पे द्वेषः बलवत् इष्टसाधनता बलवदिष्टसाधनता ज्ञानं प्रतिबन्धकं द्वेषं प्रति किं प्रतिबन्धकं बलवत् इष्टसाधनता ज्ञानं प्रतिबन्धकं कुत्र द्वेषो न जायते यद् अत्यन्तम् इष्टं तत्र द्वेषो न जायते अतः तत् प्रतिबन्धकं तेन नान्तरीयकदुःखजनके पाकादौ न द्वेषः नाम इदानीं पाकः कर्तव्यश्चेत् किं सुलभं वा पाकः सुलभश्चेत् त्वयैव कर्तुं शक्यते खलु किमर्थं मेस् मध्ये गत्वा भोजनं कर्तव्यं तर्हि कदाचित् तु तर्हि किन्तु पाकस्तु क्रियते तर्हि पाकस्तु क्रियते किमर्थं क्रियते तर्हि तद् अत्यन्तं सुखं जनयति वा पाककरणम् अत्यन्तं क्लिष्टं तथापि तत् नान्तरीयकदुःखजनकम् आन्तरीयकदुःखजनकं न भवति नाम इदानीं किञ्चित् कालं तत् दुःखं जनयति चेदपि अनन्तरं तु तत् दुःखं न जनयति पाकोत्तरं यद् भोजनं सिद्धं तस्य भोजने तावत् तृप्तिर्भवति इत्यतः किन्तु नरकादिविषये तथा नास्ति तत्र तु अत्यन्तं दुःखम् अस्ति एव किञ्चित् कालं दुःखमिति न अनन्तरमपि दुःखं भवत्येव यावत्पर्यन्तं नरके वासः तावत्पर्यन्तं दुःखम् इत्यतः तत्र पुनः अत्यन्तं द्वेषः इति उच्यते
एवमेव इदानीम् अस्माभिः इदम् आपरेशन् इत्यादिकं क्रियते। आपरेशन् करणं महान् बहु क्लेशः भवति तत्र। किमर्थं क्रियते? एतदनन्तरं सुखम् अनुभवामि इति बुद्धिरस्ति। अतः तत्र तत् नान्तरीयकदुःखजनकम्, आन्तरीयकदुःखजनकं न, नाम अत्यन्तं चिरकालं तत्र दुःखं जनयति इति न इत्यतः किञ्चित् कालदुःखजनकेपि तादृशचिकित्सादिषु शस्त्रचिकित्सादिषु अस्माभिः प्रवृत्तिर्भवति अस्माकं। तदुत्तरं प्रयत्नम्, इच्छाद्वेषः कृतिः प्रवृत्तिश्च निवृत्तिश्च तथा जीवनकारणम् एवं प्रयत्नत्रैविध्यं तान्त्रिकैः परिकीर्तितम्। तर्हि कृतेः त्रैविध्यं, प्रवृत्तिः निवृत्तिः जीवनकारणम्, इदमेव जीवनयोनियत्नः इति उच्यते। प्रवृत्तिर्नाम ज्ञायते, गमनार्थं यद्भवति यः प्रयत्नः सः प्रवृत्तिरिति। तद् विपरीतः भवति, विपरीतं भवति निवृत्तिः इति। यस्मात् किम् अग्रे अस्माभिर्न गम्यते तत्र निवृत्तिरित्युच्यते। जीवनयोनियत्नः इत्यनेन जीवनयोनियत्नः तावत् कदा इत्युक्तौ अस्माकं सुषुप्त्यवस्थायाम् अपि यत् इदं प्राणः किम् इन्हेलेशन् एण्ड् एक्सलेशन् भवति खलु, उच्छ्वासनिश्वासादिकं, तदपि क्रिया खलु। सा क्रिया जीवनयोनियत्नात् भवति। तत् कियत्पर्यन्तं भवति? जीवनयोनियत्नः इत्युच्यते। अत एव यावत्पर्यन्तं प्रारब्धं तावत्पर्यन्तं सा क्रिया प्रचलत्येव। अतः एव कोमा मध्ये भवति चेदपि तस्य जनस्य श्वासप्रश्वासादिकं तथैव भवति। अतः तत् जीवनयोनियत्नः इति तस्य संज्ञा। तत्र अदृष्टमेव कारणं भवति, अपूर्वमेव अपनं प्रारब्धमेव कारणं भवति इति उच्यते। तर्हि अत्रैव स्थापयामः। अग्रे इतः परं किञ्चित् विधिवादः इतः परं भवति, अनन्तरं पश्यामः।